जयति तेधिकं जन्मनावृजा श्रयत इन्दिरा साधु तत्र हि जयति तेधिकं जन्मनावृजा श्रयत इन्दिरा साधु तत्र हि तैत दृश्यतां त्वां दिदृक्षतां त्वयि धृता सव त्वां विचिन्वते जनार्तिहं वीरयोषितां निजजनस्मयध्वंसनस्मिता भज सखे भवेत् किं करिष्मनो जलरुहाननं चारु दर्शयन् सुरतनाथ ते शुल्कदासिकाः वरद निघ्नतो नेह किं वदः विषजलाशया द्व्यालराक्षसा द्वर्षमारुता द्वैद्युतानला वृषमयाद्भयाद्विश्वतो मुखात् वृषभते वयं रक्षितामुः सखलु गोपिका नन्दनो भवात् अखिल देहिनामन्तरात्मदृक् निखन सार्चितो विश्वगुप्तये सख उदेयिवान् सात्वतां कुले विरचिता भयं विष्णिवर्यते शरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकरग्रहम् प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनम् पणिपणार्पितं ते पदाम्बुजं कृणु कुचेषु नः क्रन्थिरुच्चयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधि करीरिमा वीरमुह्यति अधरसीधुनात्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहम् श्रवणमङ्गलं श्रीमदाततं भुवि गृणन्ति ते भूरिदा जनाः प्रहसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलम्
अर्हसि संविदो या हृदि स्पृशः कुहक नो मनः क्षोभयन्ति हे। चलसि यत्र चारयन् पशून् नलिनसुन्दरम् नाथ ते पदम् शिलतृणाङ्कुरैः सीदते दिनः कलिलता मनः कान्त गच्छति। परीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं वनरजस्वलं दर्शयन्मुहो मनसि न स्मरं वीरयच्छसि। चरणपङ्कजं शन्तमञ्चते रमणनस्तनेष्वर्पयादिहम्। सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवे स्मारणं ऋणा वितरवीरनाः ते धरामृतम्। अटति यद्भवानं हि कारणं त्रुटियुगायते त्वामपश्यता कुन्तलं श्रीमुखं च ते जडवदीक्षतां पक्ष्मनुत्रुषाम्। पतिसुतान्वय भ्रातृबान्धवान् पतिविलङ्घ्यते हेच्युतागता गतिविदस्तवोद्गीतमोहिता कितव योषिता कस्त्यजेनिषे। रहसि संविदं हृच्चयोदयं रहसिताननं प्रेमवीक्षणम् बृहदुरः श्रियो वीरवीक्षते मुहुरति स्पृहा मुह्यते मनः। व्रजवनौकसां व्यक्तिरङ्गते विजिनहं त्र्यलं विश्वमङ्गलम् भजमनाक्षनाः त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निशोधनम्। इति कूप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः। तासामाविरवुच्छौरिः स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान्मन्मथमन्मथः।